अथ प्रथमोऽध्यायस्य प्रथमः पादः वृद्धिरादेच्छदेङ्गुणः इको गुणवृद्धिः न धातुलोप आर्धधातुके नीति च दीधि वे वीटां हलोऽनन्तराः संयोगः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाझलौ ईदूदे द्वचनं प्रगृह्यम् अथ सोमाच्छे निपाते का जनाङ् ओत्सम्बुद्धौ शाकल्यस्येतावनार्षे उन्यः ऊङ् ईदूतौ च सप्तम्यर्थे दादा कुदाक् आद्यन्तवदेकस्मिन् तरप्तमपौगः बहुगणवतु दति संख्या श्नान्ता षट् दति च तक्तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषादिक्समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषा जसि प्रथमचरमतयाल्पार्धकतिपयनेमाश्च पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायां सुमज्ञात्यदनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः स्वरादिनिपातमव्ययम् तद्यतश्चा सर्वविभक्तिः कृन्मे जन्तः त्वातोऽसुन्कसुनः अव्ययीभावश्च सर्वनामस्थानं स्वर्णपुंसकस्य न वेति विभाषा इत्यनः सम्प्रसारणम् आद्यन्तो तकितो मिदचोन्त्यात्परः एचैग्रस्वादेशे षष्ठीस्थाने योगा स्थानेऽन्तरतमः मुरण्रपरः अलोन्त्यस्य निच्च आदेः परस्य अनेकाल्चित् सर्वस्य सा निवदादेशो नल्विदौ चः परस्मिन् पूर्वविदौ लपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विदिषु द्विर्वचनेचि दर्शनं लोपः प्रत्ययस्य लुक्ष्लुपः प्रत्ययलोपे प्रत्ययलक्षणं नलुमताङ्गस्य चोन्त्यादिति अलोन्त्यात् पूर्वोपधः तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादिद्युत्तरस्य स्वं रूपं शब्दस्याशब्दसंज्ञा अनुदित्सवर्णस्य चाप्रत्ययः तपरस्तत्कालस्य आदिरन्त्येन सहेता येन तस्य वृद्धिर्यस्या चामादिस्सदृद्धं तदादीनि च एङ् प्राचां देशे प्रथमोऽध्यायस्य प्रथमः पादः।